श्री पंचमुखी हनुमत पंचरत्नम श्रीराम पाद सरसीरुह भृंगराज संसार वार्धिपति तो धरणावतार दोह साध्य राज्य धनयो शिदब्र बुद्धे पंचानने मम देहि करावलंबम् आप्रातरात्रि शकुनाथ निकेतनाली संचार कृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसंगम निष्कृतं नः पंचानने मम देहि करावलंबम् षड्वर्ग वैरि सुखकृद भव दुर्गुहाया मज्ञान गाढ़तिमिराति भय प्रदायां कर्मानिलेन विनिवेशित देह धरतुः पंचानने मम देहि करावलंबम् सच्छास्त्रवार्धि परिम जन शुद्ध चित्तास् त्वत्पाद पदम परिचिन्तन मोद सांद्राः पश्यन्ति नो विषय दूषितमानसं मां पंचानने मम देहि करावलंबम् पंचेन्द्रियार्जितमखिल पापकर्मा शक्तो न भोक्तुमिव दीन जनो दयालो अत्यंत दुष्ट मनसो दृढ़नष्ट दृष्टेः पंचानने मम देहि करावलंबम् इत्थं शुभं भज कविं कटपण्डितेन पंचाननस्य रचितं खलु पंचरत्नं यः पापठीति सततं परिशुद्ध भक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीराम पाद सरसीरुह भृंगराज संसार वार्धिपति तो धरणावतार दोह साध्य राज्य धनयो शिदब्र बुद्धे पंचानने मम देहि करावलंबम् आप्रातरात्रि शकुनाथ निकेतनाली संचार कृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसंगम निष्कृतं नः पंचानने मम देहि करावलंबम् षड्वर्ग वैरि सुखकृद भव दुर्गुहाया मज्ञान गाढ़तिमिराति भय प्रदायां कर्मानिलेन विनिवेशित देह धरतुः पंचानने मम देहि करावलंबम् सच्छास्त्रवार्धि परिम जन शुद्ध चित्तास् त्वत्पाद पदम परिचिन्तन मोद सांद्राः पश्यन्ति नो विषय दूषितमानसं मां पंचानने मम देहि करावलंबम् पंचेन्द्रियार्जितमखिल पापकर्मा शक्तो न भोक्तुमिव दीन जनो दयालो अत्यंत दुष्ट मनसो दृढ़नष्ट दृष्टेः पंचानने मम देहि करावलंबम्
इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नं यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो श्रीददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपदमपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नं यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो श्रीददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपदमपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो
शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो शिददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास्त्वत्पादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो शिददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास्त्वत्पादपद्मपरिचिन्तनमोदसान्द्राः
पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पंचेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नं यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो शिददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायां कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपदमपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पंचेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नं यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो शिददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायां कर्मानिलेन विनिवेशितदेहधर्तुः
पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो शिददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो शिददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम्
षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायां कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपदमपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोःसाध्य राज्यधनयो शिददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायां कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपदमपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोःसाध्य राज्यधनयो शिददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य
कृत्यपटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपदमपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्यधनयो श्रीददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपदमपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्यधनयो श्रीददब्रबुद्धे
पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपदमपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या सन्तुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्यधनयो शिददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपदमपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या
संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो शिददब्रबुद्धे पंचानने मम देहि करावलम्बम् आप्रातरात्रिशकुनाथ निकेतनाली संचार कृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पंचानने मम देहि करावलम्बम् षड्वर्ग वैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पंचानने मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं माम् पंचानने मम देहि करावलम्बम् पंचेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पंचानने मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पंचाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो शिददब्रबुद्धे पंचानने मम देहि करावलम्बम् आप्रातरात्रिशकुनाथ निकेतनाली संचार कृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पंचानने मम देहि करावलम्बम् षड्वर्ग वैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पंचानने मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं माम् पंचानने मम देहि करावलम्बम् पंचेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पंचानने मम देहि करावलम्बम्
इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो श्रीददब्रबुद्धे पंचाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली संचार कृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पंचाननेश मम देहि करावलम्बम् षड्वर्ग वैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पंचाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं माम् पंचाननेश मम देहि करावलम्बम् पंचेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पंचाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पंचाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो श्रीददब्रबुद्धे पंचाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली संचार कृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पंचाननेश मम देहि करावलम्बम् षड्वर्ग वैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पंचाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास् त्वत्पादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं माम् पंचाननेश मम देहि करावलम्बम् पंचेन्द्रियार्जितमहाखिलपापकर्मा शक्तो
शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो शिददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास्त्वत्पादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेश मम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेश मम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो शिददब्रबुद्धे पञ्चाननेश मम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेश मम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेश मम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास्त्वत्पादपद्मपरिचिन्तनमोदसान्द्राः
पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेशमम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेशमम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो शिददब्रबुद्धे पञ्चाननेशमम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेशमम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः पञ्चाननेशमम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास्त्वत्पादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेशमम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेशमम देहि करावलम्बम् इत्थं शुभं भज कविं कटपण्डितेन पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या संतुष्टिमेति भगवानखिलेष्टदायी श्रीरामपादसरसीरुह भृङ्गराज संसारवार्धिपतितो धरणावतार दोह साध्य राज्य धनयो शिददब्रबुद्धे पञ्चाननेशमम देहि करावलम्बम् आप्रातरात्रिशकुनाथनिकेतनाली सञ्चारकृत्य पटुपादयुगस्य नित्यम् मानाथ सेवि जनसङ्गमनिष्कृतं नः पञ्चाननेशमम देहि करावलम्बम् षड्वर्गवैरिसुखकृद् भवदुर्गुहाया मज्ञानगाढतिमिरातिभयप्रदायाम् कर्मानिलेन विनिवेशितदेहधर्तुः
पञ्चाननेशमम देहि करावलम्बम् सच्छास्त्रवार्धिपरिमज्जनशुद्धचित्तास्त्वत्पादपद्मपरिचिन्तनमोदसान्द्राः पश्यन्ति नो विषयदूषितमानसं मां पञ्चाननेशमम देहि करावलम्बम् पञ्चेन्द्रियार्जितमहाखिलपापकर्मा शक्तो न भोक्तुमिव दीनजनो दयालो अत्यन्तदुष्टमनसो दृढनष्टदृष्टेः पञ्चाननेशमम देहि करावलम्बम् इत्थं शुभं भज कविं पञ्चाननस्य रचितं खलु पञ्चरत्नम् यः पापठीति सततं परिशुद्धभक्त्या सन्तुष्टिमेति भगवानखिलेष्टदायी।